जय जय श्री सुदर्शन इति श्री यतिराज सप्ततिः स्टेप 4 श्रीमान् वेंकटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं सह धर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् सह धर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् सह धर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवतीसखम् यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवतीसखम् यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवतीसखम् यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् यस्य सारस्वतं स्रोतो वकुलामोदवासितं श्रुतीनां विश्रमायालं शठारिं तमुपास्महे यस्य सारस्वतं स्रोतो वकुलामोदवासितं श्रुतीनां विश्रमायालं शठारिं तमुपास्महे यस्य सारस्वतं स्रोतो वकुलामोदवासितं श्रुतीनां विश्रमायालं शठारिं तमुपास्महे नाथेन मुनिनाथेन भवेयं नाथवानहम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् नाथेन मुनिनाथेन भवेयं नाथवानहम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् नाथेन मुनिनाथेन भवेयं नाथवानहम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् नमस्याम्यरविन्दाक्षं नाथभावे व्यवस्थितम् शुद्धसत्त्वमयं शौरेः अवतारमिवापरम् नमस्याम्यरविन्दाक्षं नाथभावे व्यवस्थितम् शुद्धसत्त्वमयं शौरेः अवतारमिवापरम् नमस्याम्यरविन्दाक्षं नाथभावे व्यवस्थितम् शुद्धसत्त्वमयं शौरेः अवतारमिवापरम् अनुज्झितक्षमायोगम् अपुण्यजनबाधकम् अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे अनुज्झितक्षमायोगम् अपुण्यजनबाधकम् अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे अनुज्झितक्षमायोगम् अपुण्यजनबाधकम् अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे विगाहे यामुनं तीर्थं साधुवृन्दावने स्थितम् निरस्तजिह्मः स्पर्शे यत्र कृष्णः कृतादरः विगाहे यामुनं तीर्थं साधुवृन्दावने स्थितम् निरस्तजिह्मः स्पर्शे यत्र कृष्णः कृतादरः विगाहे यामुनं तीर्थं साधुवृन्दावने स्थितम् निरस्तजिह्मः स्पर्शे यत्र कृष्णः कृतादरः दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोः अपूर्यतमनोरथः दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोः अपूर्यतमनोरथः
दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोः अपूर्यत मनोरथः प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् उपवीतिनम् ऊर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् शरणागतसार्थवाहमीडे शिखया शेखरिणं पतिं यतीनाम् उपवीतिनम् ऊर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् शरणागतसार्थवाहमीडे शिखया शेखरिणं पतिं यतीनाम् उपवीतिनम् ऊर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् शरणागतसार्थवाहमीडे शिखया शेखरिणं पतिं यतीनाम् प्रथयन्विमतेषु तीक्ष्णभावं प्रभुरस्मत्परिरक्षणे यतीन्द्रः अपृथक् प्रतिपन्नयन्मयत्वैः ववृधे पञ्चभिरायुधैर्मुरारेः प्रथयन्विमतेषु तीक्ष्णभावं प्रभुरस्मत्परिरक्षणे यतीन्द्रः अपृथक् प्रतिपन्नयन्मयत्वैः ववृधे पञ्चभिरायुधैर्मुरारेः प्रथयन्विमतेषु तीक्ष्णभावं प्रभुरस्मत्परिरक्षणे यतीन्द्रः अपृथक् प्रतिपन्नयन्मयत्वैः ववृधे पञ्चभिरायुधैर्मुरारेः शमितोदयशङ्करादिगर्वः स्वबलादुद्धृतयादवप्रकाशः अवरोपितवान् श्रुतेरपार्थान् ननु रामावरजः स एष भूयः शमितोदयशङ्करादिगर्वः स्वबलादुद्धृतयादवप्रकाशः अवरोपितवान् श्रुतेरपार्थान् ननु रामावरजः स एष भूयः शमितोदयशङ्करादिगर्वः स्वबलादुद्धृतयादवप्रकाशः अवरोपितवान् श्रुतेरपार्थान् ननु रामावरजः स एष भूयः अबहुश्रुतसम्भवं श्रुतीनां जरतीनामयथा यथ प्रचारम् विनिवर्तयितुं यतीश्वरोक्तिः विदधेता स्थिरनीतिपञ्जरस्थाः अबहुश्रुतसम्भवं श्रुतीनां जरतीनामयथा यथ प्रचारम् विनिवर्तयितुं यतीश्वरोक्तिः विदधेता स्थिरनीतिपञ्जरस्थाः अबहुश्रुतसम्भवं श्रुतीनां जरतीनामयथा यथ प्रचारम् विनिवर्तयितुं यतीश्वरोक्तिः विदधेता स्थिरनीतिपञ्जरस्थाः अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः महती गुरुपङ्क्तिहारयष्टिः विबुधानां हृदयङ्गमा विभाति अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः महती गुरुपङ्क्तिहारयष्टिः विबुधानां हृदयङ्गमा विभाति अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः महती गुरुपङ्क्तिहारयष्टिः विबुधानां हृदयङ्गमा विभाति अलूनपक्षस्य यतिक्षमाभृतः विभाति वंशे हरितत्वमक्षतम् यदुद्भवाः शुद्धसुवृत्तशीतलाः भवन्ति मुक्तावलिभूषणं भुवः अलूनपक्षस्य यतिक्षमाभृतः विभाति वंशे हरितत्वमक्षतम् यदुद्भवाः शुद्धसुवृत्तशीतलाः भवन्ति मुक्तावलिभूषणं भुवः अलूनपक्षस्य यतिक्षमाभृतः विभाति वंशे हरितत्वमक्षतम् यदुद्भवाः शुद्धसुवृत्तशीतलाः भवन्ति मुक्तावलिभूषणं भुवः अनपाय विष्णुपदसंश्रयं भजे कलया कयापि कलयाप्यनुज्झितम्
अकलङ्कयोगमजडाशयोदितं यतिराजचन्द्रमुपरागदूरगम् अनपाय विष्णुपदसंश्रयं भजे कलया कयापि कलयाप्यनुज्झितम् अकलङ्कयोगमजडाशयोदितं यतिराजचन्द्रमुपरागदूरगम् अनपाय विष्णुपदसंश्रयं भजे कलया कयापि कलयाप्यनुज्झितम् अकलङ्कयोगमजडाशयोदितं यतिराजचन्द्रमुपरागदूरगम् अभिगम्य सम्यगनघाः सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनम् हरिभक्तदास्य रसिकाः परस्परं क्रयविक्रयार्हदशया समिन्धते अभिगम्य सम्यगनघाः सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनम् हरिभक्तदास्य रसिकाः परस्परं क्रयविक्रयार्हदशया समिन्धते अभिगम्य सम्यगनघाः सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनम् हरिभक्तदास्य रसिकाः परस्परं क्रयविक्रयार्हदशया समिन्धते परुषातिवादपरिवादपैशुनप्रभृतिप्रभूतपतनीयपङ्किला स्वदते ममाद्य सुभगा सरस्वती यतिराजकीर्तिकतकैर्विशोधिता परुषातिवादपरिवादपैशुनप्रभृतिप्रभूतपतनीयपङ्किला स्वदते ममाद्य सुभगा सरस्वती यतिराजकीर्तिकतकैर्विशोधिता परुषातिवादपरिवादपैशुनप्रभृतिप्रभूतपतनीयपङ्किला स्वदते ममाद्य सुभगा सरस्वती यतिराजकीर्तिकतकैर्विशोधिता अनुकल्पभूतमुरभित्पदं सताम् अजहत्त्रिवर्गमपवर्गवैभवम् चलचित्तवृत्तिविनिवर्तनौषधं शरणं यतीन्द्रचरणं वृणीमहे अनुकल्पभूतमुरभित्पदं सताम् अजहत्त्रिवर्गमपवर्गवैभवम् चलचित्तवृत्तिविनिवर्तनौषधं शरणं यतीन्द्रचरणं वृणीमहे अनुकल्पभूतमुरभित्पदं सताम् अजहत्त्रिवर्गमपवर्गवैभवम् चलचित्तवृत्तिविनिवर्तनौषधं शरणं यतीन्द्रचरणं वृणीमहे श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलधे स्थलस्पृशः प्रतिपादयन्ति गतिमापवर्गिकीं यतिसार्वभौमपदसात्कृताशयाः श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलधे स्थलस्पृशः प्रतिपादयन्ति गतिमापवर्गिकीं यतिसार्वभौमपदसात्कृताशयाः श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलधे स्थलस्पृशः प्रतिपादयन्ति गतिमापवर्गिकीं यतिसार्वभौमपदसात्कृताशयाः मूले निविश्य महतां निगमद्रुमाणां मुष्णन् प्रतारकभयं धृतनैकदण्डः रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिस्वयं नः मूले निविश्य महतां निगमद्रुमाणां मुष्णन् प्रतारकभयं धृतनैकदण्डः रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिस्वयं नः मूले निविश्य महतां निगमद्रुमाणां मुष्णन् प्रतारकभयं धृतनैकदण्डः रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिस्वयं नः सन्मन्त्रवित्क्षिपति संयमिनां नरेन्द्रः संसारजिह्ममुखैः समुपस्थितं नः विश्वक्ततं विषयलोभविषं निजाभिः गाढानुभावगरुडध्वजभावनाभिः सन्मन्त्रवित्क्षिपति संयमिनां नरेन्द्रः संसारजिह्ममुखैः समुपस्थितं नः विश्वक्ततं विषयलोभविषं निजाभिः गाढानुभावगरुडध्वजभावनाभिः सन्मन्त्रवित्क्षिपति संयमिनां नरेन्द्रः संसारजिह्ममुखैः समुपस्थितं नः
विश्वक्ततं विषयलोभविषं निजाभिः गाढानुभावगरुडध्वजभावनाभिः नाथः स एष यमिनां नखरश्मिजालैः अन्तर्निलीनमपनीयतमो मदीयम् विज्ञानचित्रमनघं लिखतीव चित्ते व्याख्यानकेलिरसिकेन कराम्बुजेन नाथः स एष यमिनां नखरश्मिजालैः अन्तर्निलीनमपनीयतमो मदीयम् विज्ञानचित्रमनघं लिखतीव चित्ते व्याख्यानकेलिरसिकेन कराम्बुजेन नाथः स एष यमिनां नखरश्मिजालैः अन्तर्निलीनमपनीयतमो मदीयम् विज्ञानचित्रमनघं लिखतीव चित्ते व्याख्यानकेलिरसिकेन कराम्बुजेन उद्गृह्णतीम् उपनिषत्सु निगूढमर्थं चित्ते निवेशयितुमल्पधियां स्वयं नः पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् उद्गृह्णतीम् उपनिषत्सु निगूढमर्थं चित्ते निवेशयितुमल्पधियां स्वयं नः पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् उद्गृह्णतीम् उपनिषत्सु निगूढमर्थं चित्ते निवेशयितुमल्पधियां स्वयं नः पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटनानि बहिरन्तरुपप्लवानाम् पथ्यानि घोरभवसञ्ज्वरपीडितानाम् हृद्यानि भान्ति यतिराजमुनेर्वचांसि आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटनानि बहिरन्तरुपप्लवानाम् पथ्यानि घोरभवसञ्ज्वरपीडितानाम् हृद्यानि भान्ति यतिराजमुनेर्वचांसि आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटनानि बहिरन्तरुपप्लवानाम् पथ्यानि घोरभवसञ्ज्वरपीडितानाम् हृद्यानि भान्ति यतिराजमुनेर्वचांसि शीतस्वभावसुभगानुभवशिखावान् दोषावमर्दनियतोन्नतिरोषधीशः तापानुबन्धशमनस्तपनः प्रजानाम् रामानुजो जयति संवलितत्रिधामा शीतस्वभावसुभगानुभवशिखावान् दोषावमर्दनियतोन्नतिरोषधीशः तापानुबन्धशमनस्तपनः प्रजानाम् रामानुजो जयति संवलितत्रिधामा शीतस्वभावसुभगानुभवशिखावान् दोषावमर्दनियतोन्नतिरोषधीशः तापानुबन्धशमनस्तपनः प्रजानाम् रामानुजो जयति संवलितत्रिधामा जयति सकलविद्यावाहिनी जन्मशैलः जनिपथपरिवृत्तिश्रान्तविश्रान्तिशाखी निखिलकुमतिमाया शर्वरी बालसूर्यः निगमजलधिवेलापूर्णचन्द्रो यतीन्द्रः जयति सकलविद्यावाहिनी जन्मशैलः जनिपथपरिवृत्तिश्रान्तविश्रान्तिशाखी निखिलकुमतिमाया शर्वरी बालसूर्यः निगमजलधिवेलापूर्णचन्द्रो यतीन्द्रः जयति सकलविद्यावाहिनी जन्मशैलः जनिपथपरिवृत्तिश्रान्तविश्रान्तिशाखी निखिलकुमतिमाया शर्वरी बालसूर्यः निगमजलधिवेलापूर्णचन्द्रो यतीन्द्रः मुनिबहुमतसारामुक्तिनिःश्रेणिकेयम् सहृदयहृदयाणाम् शाश्वतीदिष्टसिद्धिः शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनानः प्रश्नवीतप्रसादम् मुनिबहुमतसारामुक्तिनिःश्रेणिकेयम् सहृदयहृदयाणाम् शाश्वतीदिष्टसिद्धिः शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनानः प्रश्नवीतप्रसादम्
मुनिबहुमतसारामुक्तिनिःश्रेणिकेयं सहृदयहृदयाणां शाश्वतीदिष्टसिद्धिः शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनानः प्रश्नवीतप्रसादम् भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहितजिह्वा दुग्धकुल्या श्रुतिनयनसनाभिः शोभते लक्ष्मणोक्तिः नरकमथनसेवास्वादनाडिन्धमानः भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहितजिह्वा दुग्धकुल्या श्रुतिनयनसनाभिः शोभते लक्ष्मणोक्तिः नरकमथनसेवास्वादनाडिन्धमानः भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहितजिह्वा दुग्धकुल्या श्रुतिनयनसनाभिः शोभते लक्ष्मणोक्तिः नरकमथनसेवास्वादनाडिन्धमानः हरिपदमकरन्दस्यन्दिनः संश्रितानाम् अनुगतबहुशाखास्तापमुन्मूलयन्ति शमितदुरितगन्धाः संयमीन्द्रप्रबन्धाः कथकजनमनीषा कल्पनाकल्पवृक्षाः हरिपदमकरन्दस्यन्दिनः संश्रितानाम् अनुगतबहुशाखास्तापमुन्मूलयन्ति शमितदुरितगन्धाः संयमीन्द्रप्रबन्धाः कथकजनमनीषा कल्पनाकल्पवृक्षाः हरिपदमकरन्दस्यन्दिनः संश्रितानाम् अनुगतबहुशाखास्तापमुन्मूलयन्ति शमितदुरितगन्धाः संयमीन्द्रप्रबन्धाः कथकजनमनीषा कल्पनाकल्पवृक्षाः नानाभूतैर्जगति समयैर्नर्मलीलां विधित्सोः अन्त्यं वर्णं प्रथयति विभोरादिमव्यूहभेदे विश्वं त्रातुं विषयनियतं व्यञ्जितानुग्रहः सन् विश्वक्सेनो यतिपतिरभूद्वेत्र सारस्त्रिदण्डः नानाभूतैर्जगति समयैर्नर्मलीलां विधित्सोः अन्त्यं वर्णं प्रथयति विभोरादिमव्यूहभेदे विश्वं त्रातुं विषयनियतं व्यञ्जितानुग्रहः सन् विश्वक्सेनो यतिपतिरभूद्वेत्र सारस्त्रिदण्डः नानाभूतैर्जगति समयैर्नर्मलीलां विधित्सोः अन्त्यं वर्णं प्रथयति विभोरादिमव्यूहभेदे विश्वं त्रातुं विषयनियतं व्यञ्जितानुग्रहः सन् विश्वक्सेनो यतिपतिरभूद्वेत्र सारस्त्रिदण्डः लक्ष्यं बुद्धेरसिकरसनालास्य लीलानिदानम् शुद्धास्वादं किमपि जगति श्रोत्र दिव्यौषधं नः लक्ष्यालक्ष्यैः सितजलधिवद्भाति तात्पर्यरत्नैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः लक्ष्यं बुद्धेरसिकरसनालास्य लीलानिदानम् शुद्धास्वादं किमपि जगति श्रोत्र दिव्यौषधं नः लक्ष्यालक्ष्यैः सितजलधिवद्भाति तात्पर्यरत्नैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः लक्ष्यं बुद्धेरसिकरसनालास्य लीलानिदानम् शुद्धास्वादं किमपि जगति श्रोत्र दिव्यौषधं नः लक्ष्यालक्ष्यैः सितजलधिवद्भाति तात्पर्यरत्नैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमतीं यतिपतिसम्प्रदायनिरपायधनोपचिताः मधुकरमौलिदघ्नमददन्तुरदन्तिघटा करटकटाहवायिघनशीकरशीभरिताम् स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमतीं यतिपतिसम्प्रदायनिरपायधनोपचिताः मधुकरमौलिदघ्नमददन्तुरदन्तिघटा करटकटाहवायिघनशीकरशीभरिताम् स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमतीं यतिपतिसम्प्रदायनिरपायधनोपचिताः
ಮಧುಕರಮೌಳಿದಘ್ನಮದದಂತುರದಂತಿಘಟ ಕರಟಕಟಾಹವಾಗಿ ಘನಶೀಕರಶೀಭರಿತಾಂ ನಿರುಪಧಿರಂಗವೃತ್ತಿರಸಿಕಾನ್ ಅಭಿತಾಂಡವಯನ್ ನಿಗಮವಿಮರ್ಶಕೇಲಿರಸಿಕೈರ್ನಿಭೃತೈರ್ವಿಧೃತಃ ಗುಣಪರಿಣದ್ಧಸೂಕ್ತಿದೃಢಕೋಣವಿಘಟ್ಟನಯ ರಟತಿ ದಿಶಾಮುಖೇಷು ಯತಿರಾಜಯಶಃ ಪಟಃ ನಿರುಪಧಿರಂಗವೃತ್ತಿರಸಿಕಾನ್ ಅಭಿತಾಂಡವಯನ್ ನಿಗಮವಿಮರ್ಶಕೇಲಿರಸಿಕೈರ್ನಿಭೃತೈರ್ವಿಧೃತಃ ಗುಣಪರಿಣದ್ಧಸೂಕ್ತಿದೃಢಕೋಣವಿಘಟ್ಟನಯ ರಟತಿ ದಿಶಾಮುಖೇಷು ಯತಿರಾಜಯಶಃ ಪಟಃ ನಿರುಪಧಿರಂಗವೃತ್ತಿರಸಿಕಾನ್ ಅಭಿತಾಂಡವಯನ್ ನಿಗಮವಿಮರ್ಶಕೇಲಿರಸಿಕೈರ್ನಿಭೃತೈರ್ವಿಧೃತಃ ಗುಣಪರಿಣದ್ಧಸೂಕ್ತಿದೃಢಕೋಣವಿಘಟ್ಟನಯ ರಟತಿ ದಿಶಾಮುಖೇಷು ಯತಿರಾಜಯಶಃ ಪಟಃ ಇದಂ ಪ್ರಥಮಸಂಭವತ್ಕುಮತಿಜಾಲಕೂಲಂಕಷಾಃ ಮೃಷಾಮತವಿಷಾನಲಜ್ವಲಿತಜೀವಜೀವಾತವಃ ಕ್ಷರಂತ್ಯಮೃತಮಕ್ಷರಂ ಯತಿ ಪುರಂದರಸ್ಯೋಕ್ತಯಃ ಚಿರಂತನಸರಸ್ವತೀ ಚಿಗುರಬಂಧಸೈರಂಧ್ರಿಕಾಃ ಇದಂ ಪ್ರಥಮಸಂಭವತ್ಕುಮತಿಜಾಲಕೂಲಂಕಷಾಃ ಮೃಷಾಮತವಿಷಾನಲಜ್ವಲಿತಜೀವಜೀವಾತವಃ ಕ್ಷರಂತ್ಯಮೃತಮಕ್ಷರಂ ಯತಿ ಪುರಂದರಸ್ಯೋಕ್ತಯಃ ಚಿರಂತನಸರಸ್ವತೀ ಚಿಗುರಬಂಧಸೈರಂಧ್ರಿಕಾಃ ಇದಂ ಪ್ರಥಮಸಂಭವತ್ಕುಮತಿಜಾಲಕೂಲಂಕಷಾಃ ಮೃಷಾಮತವಿಷಾನಲಜ್ವಲಿತಜೀವಜೀವಾತವಃ ಕ್ಷರಂತ್ಯಮೃತಮಕ್ಷರಂ ಯತಿ ಪುರಂದರಸ್ಯೋಕ್ತಯಃ ಚಿರಂತನಸರಸ್ವತೀ ಚಿಗುರಬಂಧಸೈರಂಧ್ರಿಕಾಃ ಸುಧಾಶನಸುದುರ್ಗ್ರಹಶ್ರುತಿಸಮಷ್ಟಿಮುಷ್ಟಿಂಧಯಃ ಕಥಾಹಮಸೌಗತಾನ್ ಕಪಟಸೌಗತಾನ್ ಖಂಡಯನ್ ಮುನಿರ್ಮನಸಿ ಲಕ್ಷ್ಮಣೋ ಮುದಮುದಂಜಯತ್ಯಂಜಸಾ ಮುಕುಂದಗುಣಮೌಕ್ತಿಕಪ್ರಕರಶುಕ್ತಿಭಿಃ ಸೂಕ್ತಿಭಿಃ ಸುಧಾಶನಸುದುರ್ಗ್ರಹಶ್ರುತಿಸಮಷ್ಟಿಮುಷ್ಟಿಂಧಯಃ ಕಥಾಹಮಸೌಗತಾನ್ ಕಪಟಸೌಗತಾನ್ ಖಂಡಯನ್ ಮುನಿರ್ಮನಸಿ ಲಕ್ಷ್ಮಣೋ ಮುದಮುದಂಜಯತ್ಯಂಜಸಾ ಮುಕುಂದಗುಣಮೌಕ್ತಿಕಪ್ರಕರಶುಕ್ತಿಭಿಃ ಸೂಕ್ತಿಭಿಃ ಸುಧಾಶನಸುದುರ್ಗ್ರಹಶ್ರುತಿಸಮಷ್ಟಿಮುಷ್ಟಿಂಧಯಃ ಕಥಾಹಮಸೌಗತಾನ್ ಕಪಟಸೌಗತಾನ್ ಖಂಡಯನ್ ಮುನಿರ್ಮನಸಿ ಲಕ್ಷ್ಮಣೋ ಮುದಮುದಂಜಯತ್ಯಂಜಸಾ ಮುಕುಂದಗುಣಮೌಕ್ತಿಕಪ್ರಕರಶುಕ್ತಿಭಿಃ ಸೂಕ್ತಿಭಿಃ ಕವಿತಾರ್ಕಿಕಸಿಂಹಾಯ ಕಲ್ಯಾಣಗುಣಶಾಲಿನೇ ಶ್ರೀಮತೆ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತಗುರವೇ ನಮಃ ವಾದಿತ್ವಿಪಶಿರೋಭಂಗಪಂಚಾನನ ಪರಾಕ್ರಮಃ ಶ್ರೀಮಾನ್ ವೆಂಕಟನಾಥಾರ್ಯ ಸ್ಥಿರಂ ವಿಜಿಗತಾಂ ಭುವಿ ಶ್ರೀಮತೆ ನಿಗಮಾಂತಮಹಾದೇಶಿಕಾಯ ನಮಃ.